ओम नमो भवान्यै। हरिशंख कृपान खेटवानां सुदना सकल दर्शनी ददानां भवतामैषोत्तमां समस्तां नवदुर्गा सुचे दुर्गां। ओम शंख त्रिशूल शरसापकरा त्रिनेत्रां तग्मे तरां शुकलया विलसत् करीटां सिताम् असुरसैन्यमितां सुदुर्गां ध्रुवा निभां दुर्ध्वकरां नमः मे। ओम खलु खलु पतन्ते चक्रमलि सुभ्रन् मधु मधु प्यवन्ते कण्ठिकाभगन्ति दुर्धमपि अरन्त्रे साधिका पुषन्ते जयति जगदेवी चन्द्रनी क्रीडन्ति। ओं चतुर्भसमेकवक्त्रां पुरुषोवदन प्रेम हरिशक्तिधरां देवीं वरदा पाणि विश्वमहारोद्रे भुजगणपवीते भवानीं कालसमार पद्मुद्रा विभूषे जगतिं करीं ब्रह्मा विष्णु रुद्राभिषो स्थलं परमेशानि नौम्य विघ्नारे। ओम नमो भवान्यै। कलाश्रीरम्बे देव देव महेश्वरं जानो प्रथमासीनं प्रसन्नमुचक सुरसुररत्नं जायुगं प्रेम प्रणमीशरसानन्दे बुधाजलभाषे सुनत किशोरोवाच। देव देव जगन्नाथ संशोध महाम रैसमीकमिष्यामि पुष्टां देवता यथा कस्य श्रुतिमिति विनश्ये वर्ते वृत्तं नाथ त्वया किं परं पर इति पुष्टः देवो नन्दिनो जगद्गोर। प्रवाच भगवाने को श्री भगवानोवाच। साधु साधु गणा श्रेष्ठ पुष्टात्म च स्कन्दयाप्यं योग्यं रहस्यं कथयामेत् पराकल्पके लोकाते वन्त्रिमयी शक्ते मूलप्रकृतिसङ्गे त्यां सम्पन्यं तदमेव विभेत् चेतनीतया शक्ते त्वसङ्कल्पजालस्य मनुष्ठानीषु इष्टे परमाशक्ते मिलितं ताप तुलवाकित व्याख्याता शब्दमयी पर तादृशी जगन्माता विदमाता सरस्वत रमणी वैष्णविरोधिनी कमरी पार्वती सदा बदा शांता सर्वमंगलमाये। तैत सुष्टे वेश्मनाधारं सदाये तैत पालते सर्वे तुम्ही प्रियेत अर्चा प्रणता दाता सर्वाविमचेत अरंता सुधा सैव सरस्वती प्रदाये तया स्वानुग्रहे देव त्वमिव सुतवान् सहस्रनाभिर्देव त्रैलोक्यं परपूजेत स्वेन त्वष्टाम विन प्रवेशे त्रिभ्या प्राप्तम् ऐश्वर्य परमं तत्प्रभा मया स्वस्थं जगतिं चराचर सुसरासुरगन्धर्व अखरामनवान् सुमेधं सुमन्त्रं सुशीलमनकान् सरासरग्रहणं क्षेत्रं पञ्चभूतमनामेन नन्दिसहस्रेण सुमेन सर्वं सुमेन परपराशक्ते ममानुग्रहकारे इति परतं देव शरचरणगुणं प्रणमी शरसानन्दी प्रवाच परमेश्वर श्रीनाथ किशोर वाच। भगवान् देवदेवेश लोकनाथ जगत्मत भक्तं त्वं न दास्म्य प्रसादकृपात्मे देव्यास्तुम्य पुण्यं दुर्लभं सर्वरे देव प्रवाच। शून्य भगवान् वाच। महाभागो स्मृजनं शो सहस्रनामेर्देव सिद्धं सुखमुखेन सुषेभे प्राप्त प्रथम समय त्रिकालं सत्यायोक्तं नाथ पर्तनो। मीने मारा पाहन अस्य श्री भवानी सहस्रनाम जनसे मार देव ऋषा अनुस्ता छंदा आद शक्ति भगवती भवाई देवता ह्रीं श्रीं शक्ति कीं क्लीं आत्मे पारनिवारणतं श्री दुर्गा शारिका महाराज्ञा देवी प्रसन्नतं सुफल प्राप्तं पाठे होम तसर ब्रह्माले धावल मासे अधिक अधिक मासे शुक्लपक्षाम् अष्टम्याम् आजके गुरुवार स्नायताम् आत्मकपाल भक्ति गंगा भक्ति अमरावती कालिका भक्ति सतलक्ष्मी महालक्ष्मी मातृपोर देवे प्रसन्न सुफल प्राप्तं पाठे होमे विनियोग करे मारा कार्यासन एक विराय कृष्णाम नमः महामाया तर्जाम नमः पार्वती मजभ्याम नमः विष्प्रया नमकाम नमः गौरी कर्षकाम नमः कतल कर्षभ्याम नमः। षट्नासन एक विराय हृदयाय नमः महामाय षट्से स्वाहा पार्वती सुखाय वश कृष्णाय कवचाय गौरी नेत्राय वश करतल पुष्टाभ्याम। आ महाराज ये अत महाराज करनस मज लेखुन ध्यान। ॐ बालार्कमण्डलाभासं चतुर्बाहुं त्रिलोचनं पाशां कुशलं चापं धारयन्ति शिवार्धेन्द्र वैद्याम् अम्बोजपाशुने कपालहस्तां रक्ताङ्गरागरचनां वर्णां त्रिनेत्रां ध्याये शुभस्वन्तां पद्मीलागीं त्रयो आहुती घेऊन बीजत्राय वेदमये तत्प्रणाय धीमहि तन्नो प्रचोदयात् स्वाहा। बीजत्राय वेदमयि तत्प्राय धीमहि तन्नो प्रचोदयात् स्वाहा। बीजत्राय वेदमयि तत्प्राय धीमहि तन्नो प्रचोदयात् स्वाहा। ओम श्रीं श्रीं ओम ओम ह्रीं श्रीं श्रीं भवानी हुं फट् स्वाहा। ओम श्रीं श्रीं ओम ओम ह्रीं श्रीं भवानी हुं फट् स्वाहा। ओम श्रीं श्रीं ओम ओम ह्रीं श्रीं भवानी हुं फट् स्वाहा। गर्त मारावा तयारी आहुती तर घ्यावं। ओम महाविद्याय स्वाहा, जनमात्रे स्वाहा, महालक्ष्मी स्वाहा, विष्णुप्रियाय सुप्रियाय स्वाहा, विष्णुमाय स्वाहा, शुभाय स्वाहा, शांताय स्वाहा, सिद्धार्थ्य स्वाहा, सिद्धार्थ सरस्वती स्वाहा, क्षमाय स्वाहा, कांतिय स्वाहा, प्रभाय स्वाहा, ज्योत्स्नाय स्वाहा, पार्वत्य स्वाहा, सर्वमंगलाय स्वाहा, हिमबलाय स्वाहा, चंडिकाय स्वाहा, दाताय स्वाहा, पद्माय स्वाहा, लक्ष्मी स्वाहा, हरिप्रियाय स्वाहा, त्रिपुराय स्वाहा, नंदिन्याय स्वाहा, नंदाय स्वाहा, सुनंदाय स्वाहा, सर्वताय स्वाहा, यज्ञविद्याय स्वाहा, महामाये स्वाहा, वेदमात्रे स्वाहा, सुधाय स्वाहा, नृत्य स्वाहा, प्रीतिय स्वाहा, प्रथाय स्वाहा, प्रजाय स्वाहा, मृडाय स्वाहा, विश्वासिने स्वाहा, सदिविद्याय स्वाहा, महाशक्त्यै स्वाहा, पृथिव्यै स्वाहा, नारसेवताय स्वाहा, पुरुषप्रियाय स्वाहा, कांत्याय स्वाहा, कामनाय स्वाहा, लोचनाय स्वाहा, प्रहलादिन्यै स्वाहा, महामात्रे स्वाहा, दुर्गाय स्वाहा, दुर्गतिनाशिने स्वाहा, ज्वालामुख्ये स्वाहा, सुगत्राय स्वाहा, ज्योतिषे स्वाहा, कुमदासिने स्वाहा, दुर्गमाय स्वाहा, दुर्लभाय स्वाहा, विद्याय स्वाहा, सर्वगत्यै स्वाहा, पुरोवासिन्यै स्वाहा, अपर्णाय स्वाहा, शाबरीमायाय स्वाहा, मधुराय स्वाहा, मधुहासिने स्वाहा, कुलवाक्षुरे स्वाहा, नित्याय स्वाहा, चित्रकलाय स्वाहा, कुशने स्वाहा, कुमेशने स्वाहा, निलाय स्वाहा, बिरोडाय स्वाहा, विवासिने स्वाहा, लंबोदरे स्वाहा, महाकाल्य स्वाहा, विद्याविधीश्वरे स्वाहा, नरेश्वरे स्वाहा, सत्याय स्वाहा, सर्वसौभाग्यवर्धिने स्वाहा, सुवृष्णे स्वाहा, नारसिंहे स्वाहा, वैष्णवे स्वाहा, मोदने स्वाहा, कात्यायने स्वाहा, चंपाये स्वाहा, सर्वसंपत्कारिणे स्वाहा, नारायणे स्वाहा, महानिद्राय स्वाहा, योगनिद्राय स्वाहा, प्रभावते स्वाहा, प्रभापारमिताय स्वाहा, प्रगाय स्वाहा, ताराय स्वाहा, मधुमत्याय स्वाहा, मध्यव्याय स्वाहा, किरणवजाराय स्वाहा, कालिकाय स्वाहा, सिंहाने स्वाहा, ओंकाराय स्वाहा, वजाकाराय स्वाहा, चेतनाय स्वाहा, कोपकृते स्वाहा, ओम अर्धबिंदुधराय स्वाहा। तिजुसे शुक्लमसे जूत्रमसे धामासे जातवेसे सुनाम सोमा रात्रियतो निधे हाति वे देव साना वर्ष दागुनिते विश्वानामने संधे दार्ति तिगना ओम दाराय स्वाहा। बोल जगत मामा शारिका भगत की जय, रागना भगत की जय, ज्वाला भगत की जय, आज के आनंद की जय। ओम या देवी शवकेशवादिजनी या वै जगत रूपिणी या ब्रह्मादिकांत जनता नंदन समदायनी या पंच प्रणमिनी या चेंद कला मालिनी सा पाया परदेवता भगवती शुराजुरा जेश्वरी। सुचक्र तन परपरा मुजराजराजेश्वरी। ओम विश्वमात्रे स्वाहा, कलावते स्वाहा, पद्मावते स्वाहा, सुभद्राय स्वाहा, पद्मबुधाय स्वाहा, सरस्वते स्वाहा, कुडासनाय स्वाहा, जगमदात्रे स्वाहा, बुधमात्रे स्वाहा, जनश्रीय स्वाहा, जितराय जनमात्रे स्वाहा, जितराय स्वाहा, शारदाय स्वाहा, हंसवाने स्वाहा, राजलक्ष्मी स्वाहा, शुभष्टकाराय स्वाहा, सुधाकाराय स्वाहा, सुधामिकाय स्वाहा, राजनीत्य स्वाहा, त्रिये स्वाहा, वार्ताय स्वाहा, दंडनीत्य स्वाहा, क्रियावते स्वाहा, सद्भूताय स्वाहा, नारायणे स्वाहा, श्रद्धाय स्वाहा, सद्गत्य स्वाहा, सुप्रदाय स्वाहा, निसंध्य स्वाहा, मदाकने स्वाहा, गंगाय। गंगाये सा यमुनाये स्वा सरस्वती सा गोदावरी सा विपाशाये सा कावेरी सा शद्दुकाये सा सुरवे सा चंद्रभागाये सा कौशिके सा गोंडके सा शुचिये सा नर्मदाये सा कर्मनाशाये सा चर्मनावते सा देवकाये सा वित्रवते सा वितस्ताये सा वरदाये सा नरवाहनाये स्वाम सत्ये सा पतिव्रताये सा साधिवे सा सूक्ष्ये सा कुटुंबासिने सा एकाशे सा सहस्राग्रे सा सुषेण स्वाये सा भगमाल्ये सा सेनाये सा श्रेणीये सा पताकाये सा सुहिमाये सा यदकाख्ये सा पताकने सा दयारंभाये सा विपचेप प्रियाये सा परापर कलात्याये सा त्रिशक्ते सा मोदायिने सा इंद्रिये सा महेशिने सा ब्राह्मणे सा कुमारे सा कुलवासिने सा इच्छाये सा भगवते सा शक्तिये सा कामदेवे सा कृपावते सा व्रजयुधाये सा वर्षस्थाये सा चंडीये सा चंड पराक्रमाय सा गौरी सा सुवर्णवर्णाय सा सविस्थित संहारकारणे सा एकाय सा अनेकाय सा महेशाय सा शतवाय सा महाभुजाय सा भुजंग भूषणाय सा भूषणाय सा षट्चक्र कामनवासिने सा षट्वेदने सा स्वामाय सा कांताय सा काय स्वाहा। तिसरे शुक्लमध्ये सूत्रमध्ये दामासे प्रिय देवता देवता यो गृहणामि देवस्था यो गृहणामि सुस्मितायै स्वाहा। बीज विराखजरसो या सप्त सप्ते तीर्थे सप्तषे प्रणतांग कजुगा या सप्तलोकात्र काश्मीर प्रवेश महद्यनगरे प्रत्यंत पीठे सुता देवे संपत् संयुता भगवती सुशारिका पातुना त्वदन्यापा नेभ्यामभय वरदो नेवतिगणा त्वमेकानै वासी प्रकरटिवराभीति भिन्यात् मयात्रात्रं दातवरमपि चुवाचा समुदिकं शरण्ये लोकानां तव हि नावे विनपुनों सुमुखै स्वाहा क्षमाये स्वाहा मूल प्रकटे स्वाहा ईश्वरे स्वाहा जाये स्वाहा बोवनाय सा पुरुषात प्रवृत्ते सा रक्ताय सा नीलाय सा सीताय सा श्यामाय सा ओम कृष्णाय सा पीताय सा कुब्राय सा खुदाय सा तृष्णाय सा जरावृताय सा त्वरेण्य सा कनालयाय सा कालाय सा काष्ठाय सा मुहूर्ताय सा निमेषाय सा कालरूपणे सा सकररमणाय सा नासाय सा सुष्ये सा सुपुष्पत्ये सा रसाय सा गंधप्रियाय सा सुगंधाय सा सुपुष्णाय सा मनोगत्ये सा मनोगबने सा मृगांख्ये सा कपूर मोदधारणे सा पद्मयोने सा सुकृष्णे सा सुलिंगाय सा भगरूपणे सा योगमुद्राय सा महामुद्राय सा केचरे सा किंग्रामण्ये सा मधुश्रिये सा माधुवल्ये सा मधुमताय सा मधुदताय सा मातंगे सा शुक्रास्ताय सा पुष्पाबानाय सा ईशाजिने सा रक्तांबराय सा दीक्षाय सा ओ रक्त पुष्पवासिने सा शुभावरपंतराय सा धीराय सा महाशोताय सा विष्णुप्रियाय सा स्वेनाय सा पद्मस्ताय सा मुक्तार विभूषणाय सा कुपुर मुहूर्ता श्वासाय सा पद्मिने सा पद्ममुद्राय सा खड्गिने सा चक्रस्ताय सा भूषंगे सा पराजिहाबुदाय सा चापने सा पाशस्ताय सा त्रिशूल वरदान्ये सा सुवाहनाय सा शब्दस्ताय सा मूर्वाहनाय सा वरायुधाय सा वीराय सा वीरपानमुदो कटाय सा वज्राय सा वज्राराय सा जयाय सा शाकंबरे सा शुभाय सा विजयाय सा जयंते सा सुत्ते सा शुकनाशिने सा अनंत वर्ते सा भेदशक्ते सा भेददाय सा वरदायने सा शीतलाय सा सुशीलाय सा बालगृह निवासिने सा कुमार्य सा सुवर्णाय सा कामाख्याय सा कामवंताय सा जालंधर धराय स्वाहा। शुक्लमसे सूत्रमसे दामासे प्रियो देवतानं देवता यो गृह्णामि देवस्था यो गृह्णामि ओम अनंताय हि स्वाहा। ओम काला ब्रह्मा कटाख्याय अरकुलपैदां मूलमन्दे दुरेखां शङ्खं चक्रं कृपानं त्रिदशपरिकरै रुद्रन्ते त्रिनेत्रां सिंहस्कन्दादिरूढां त्रिभुवनमखिलं तेजसा पूरयन्ति ध्याये दुर्गा जयाख्यां त्रिदश परिवर्तां सेवतां सेति कामयी। कामरूप निवासिने स काम बीजवते स सत्याय स सद्धर्मपरायणाय स सुत्माय स सूक्ष्माय स शिवबोधने स षट्कोणाय स त्रिकोणाय स त्रिनेत्राय स त्रिपुर सुंदरे स वैश्विराय स ये वैश्वरूढ़ाय स महिषासुरधात्ने स सुवर्णप्रहाय स दीप्ताय स दीपान्वाकास्माय स कपालभूषणाय स काल्ये स कपालमालपदाने स कपालकुण्डलाय स दीर्घाय स शिवादूते स धनवट्ये स सिद्धाय स बुद्धाय स नित्यादाय स सत्यमार्ग प्रबोधिने स कुमग्रीवाय स वसुमते स चतुषावकलाय स्वाहा जगद्गर्भाय स कुंडलान्य स भुजंगकारशान्य स पुरोहित पद्माय स नाभ नाल मनोल्ये स मूलाधाराय स निराकाराय स वायुकुंड लयाय स वायुकुंड सुखासनाय स निराधाराय स निराश्रयाय स श्वासोश्वास गते स जीर्वाय स गृहिण्ये स विश्वश्रेष्ठाय स वत्सुनाश्रिताय स षट्सुरापरावलोभमाये स तपस्विने स तापसिद्धे स तपासिद्धे स तपा प्रियाय स तवो निष्ठाय स तवो युक्ताय स तपास्यद्युदायिने स शब्दात्मयी मूर्ती स शब्दात्मयी श्रियाय स देहपुष्टे स मनपुष्टे स अनुपुष्टे स वलोदिताय स औषधे स वैदमात्रे स दैवशक्ते स प्रभावन्ये स वैदाय स वैदचिकित्साय स सुनाय स रोगनाशिने स मूर्याय स मृगमासादाय स मधुवते स मूला मृगलोचनाय स वाग्राय स बद्रूपाय स बद्रूपाय स बलोदत्ताय स वन्द्ये स वदासुतकाराय स कार मधु विमोचने स शृंखलाय स कलहाय स वृत्ते स दृढ़ बंध विमोचने स अंबिकाय स अंबालिकाय स अंबाय स सुवृक्षाय स साधुजनार्चिताय स कोलकीय स कोलविद्याय स शुक्लाय स कोलपूताय स कालचक्र ब्रह्माय स भ्राताय स ओहो विभ्वाय स ब्रह्मनाशिने स वाताय स मेघमालाय स्वाति शुक्लमसे रुद्रमसे दामसे प्रयो देवतानं देवताभ्यो गृह्णामि देवताभ्यो गृह्णामि। ओम स्वस्त्यै स्वाहा। बोल जगजननी महामाया शारिका भगवती की जय। भक्तानां सिद्धिदात्री नलुकरां श्वेतपद मासनस्थां लक्ष्मी रूपा त्रिनेत्रां हिमकरवदना सर्वदा ते द्रहन् त्रे वाग्ये शेषेद कर्त्री सकल मुनिजनैः सेवता या भवानी नौमि हम नौमि हम त्वां हरिहर प्रणतां शारिकां नौमि नौमि। निर्गुणे निष्क्रिये सच्चिदानंद रूपेणे नमोस्तुति महाराज्ञी पाय मां शरणागतौ। ओम सस्वर्धने स्वाहाकाराय स्वाहा स्वाहा उकाराय स्वाहा एकारूपणे स्वाहा हिमकार्ये स्वाहा बीज रूपाय स्वाहा किलिम ग्राय स्वाहा अंबरवासने स्वाहा सर्वकिरमयी शक्त्ये स्वाहा अखराय स्वाहा वरमालिन्ये स्वाहा सुदूर रून वक्त्राय स्वाहा सुदूर तिलक प्रियाय स्वाहा वशाय स्वाहा वशबीजाय स्वाहा लोकवशवावन्ये स्वाहा निपवशाय स्वाहा निपवशनाय स्वाहा निपवशकर्णे स्वाहा क्रियाय स्वाहा मायशे स्वाहा निपमायाय स्वाहा निपमन्याय स्वाहा निपनदने स्वाहा निप धर्म मन्ये स्वाहा धन्याय स्वाहा धन धान वर्धने स्वाहा चतुर्वर्गमये स्वाहा चतुर्वर्गमयी पूजताय स्वाहा सर्वधर्ममयी सिद्धिये स्वाहा चतुर श्रमवासिने स्वाहा ब्राह्मणे स्वाहा क्षेत्रियाय स्वाहा वैश्याय स्वाहा शूद्राय स्वाहा अवर वर्णाजाय स्वाहा वेद मार्ग रताय स्वाहा यज्ञाय स्वाहा वेद विश्व विभावने स्वाहा अस्त्रमयी विद्याय स्वाहा वर्षासधारणे स्वाहा सोमधाय स्वाहा सत्यमेधाय स्वाहा भद्रकाल्ये स्वाहा अपार्षदाय स्वाहा गायत्र्य स्वाहा सत्क्रिय स्वाहा संध्याय स्वाहा सावित्रे स्वाहा त्रिपदाश्रयाय स्वाहा त्रिसंध्याय स्वाहा त्रिपदे स्वाहा धात्रे स्वाहा। सुपर्वणाय सा सामगाय सा पांचाले सा भालकाय सा भाल सा भालक्रीड़ाय सा सेनातने सा गर्भधाराय सा शून्याय सा गर्भशयी निवासिने सा सुराहृदार कृताय सा पूतनाय सा तलोतमाय सा लज्जाय सा रसवते सा नंदाय सा भावने सा पापनाशिने सा पटारमधराय सा गीतीय सा सुगीते सा ज्ञानलोचनाय सा सप्त स्वरमति तंत्रे सा षट् मधि द्वेधाय सा मूर्छा ग्राम संस्थाय सा सुवस्थाय सा सुवस्तवासिने सा अटाटासिने सा प्रीताय सा प्रीतासिन वासिने सा निपगृत प्रियाय सा आमकाय सा तुष्टवाय सा पुष्टवाय सा अख्याय सा निष्ठाय सा सतिप्रियाय सा प्रज्ञाय सा लोकश्रे सा सुरतमाय सा सविधाय सा ज्वालिने सा ज्वालाय सा विश्वमोह निनाशिने सा ओम शार्य स्वाहा। शुक्लमसे सूत्रमसे नामासे प्रियो देवता न देवता युग्यो गृहनामी देवस्था युग्यो गृहनामी ओम नागधम्न्यैः स्वाहा। विद्यां परां कचतं परमां केचत् आनन्दमेव कचत् कचत् समायां तो विश्वमामुपरे वयमाम् अनहं साक्षात् अपहर कर्णा गुरुमूर् त्वमेव। कुलकर्लाय सा अमृतमेवाय सा भूतभीततः रखाय सा भूतभाषणाय सा राक्षे सा राक्षे सा रात्रे सा धीरनिन्द्राय सा विद्यादेवगतिने सा चंद्रकामे सा चंद्रकांते सा सूर्यकांते सा निशाचरे सा डाकने सा शाकने सा शियाये सा हाकने सा चक्रवाकिने सा सीता प्रियाय सा स्वांगाय सा सकलाय सा वन देवताय सा गुरु रूपधराय सा गुरुवे सा मृत्युवे सा महार्ये सा विशारादाय सा महामायाय सा ओम विदनंद्राय सा रंदाय सा मृत्युविनाशिने स्वा चंद्रमंडल लमसकाशाय सा चंद्रबलवासिने सा अन्य महादगुणोपेताय सा ओ सप्रहाय सा कामरूपने सा अटाशद प्रदाय सा प्रौढ़ाय सा दुष्टानवादिने सा अनादिता पुष्ट्यै सा चतुर्बाहुने सा चतुर्मुखे सा चतुर्शुभ दशाने सा चतुर्वर्ग फल प्रदाय सा काशपुष्प प्रीत काशाय सा शर्कुमलोचनाय सा भूताय सा भव्याय सा भविष्याय सा शैलजाय सा शैलवासिनी सा वाम मार्गरत्ताय सा वामायना स्वाहा शिवा वाम वासने सा वामाचार प्रियाय सा तुष्टाय सा लोपमुद्राय सा प्रबोधने सा भूतवने सा परमात्मने सा भूतभावने सा मंगलाय सा सुशीलाय सा परमात्म प्रबोधिकाय सा दक्षिणाय सा दक्षिमूर्त्याय सा दक्षिणाय सा हरिप्रियाय सा योगने सा योगयुक्ताय सा योग गंगाय सा ध्यानशालिनी स्वाहा योग पटाधराय सा मुक्ताय सा मुक्ता ना परमागते सा नारसिंहे सा जन्मात्रे सा त्रिवर्ग फलदाय सा धर्मदाय सा धनदाय सा कामदाय सा मुखदाय सा क्षतोते सा साखने सा क्षणदाय सा दक्षाय सा दक्षिजाय सा कोटप्रियापन्ने सा कृतीय सा कात्यायने सा सुचय सा सुचिंताय सा कायोप्रियाय सा सत्या घमाय सा वैस्ताय सा काव शक्ति सा कविवंताय सा मीना पुत्रे सा ओम सती मात्रही स्वाहा। शुक्लमसे सूत्रमसे नामसे प्रयो देवता न देवता युगो गृहनामि देवस्था युगो गृहनामि ओम मेनाक भग्नहि स्वाहा। बोल जगत जिन महामाया रागना भगवती की जय। मुझ भवानी त्वं दासे मयि वितर दृष्टं स्वकरुणा इति स्तोत्रं वाचं कथमिति भवानी त्वमिति या तदैव त्वं तस्मै निजसि निज सायोज पद मुकुंद ब्रह्मेन्द्र सुपट मुकट नीराजिति पद। ओम रागनी सुधा भगवती भक्तो प्रसन्न त्वरिते स्वाहा सुधामने स्वाहा सुधामाये स्वाहा सुधामाये स्वाहा धामशालिने स्वाहा। सुभागाधान्ये स्वाहा देव्यै स्वाहा सुभागायै स्वाहा सुचुर्वन्ये स्वाहा श्रुत्यै स्वाहा कृत्यवासनायै स्वाहा करालायै स्वाहा कालीनाशने स्वाहा रक्तबीज प्रबोधने स्वाहा शुद्धे स्वाहा सुजस्तन संतते स्वाहा जगज्जीवाय स्वाहा जगत अंबिकाय स्वाहा जगत हृषाय स्वाहा चामी कर रुचाय स्वाहा चामशा शोषकलाय स्वाहा यत्पदावन्दाय स्वाहा यज्ञे स्वाहा दंडार्जिताय स्वाहा चित्रने स्वाहा चित्रमायाय स्वाहा विचित्राय स्वाहा भुवनेश्वरे स्वाहा चामडाय स्वाहा मडहस्ताय स्वाहा चंडमंडमंडुराय स्वाहा अष्टमे स्वाहा एकादशे स्वाहा पूर्णाय स्वाहा नवमे स्वाहा चतुर्दशे स्वाहा अमाय स्वाहा कलशसाय स्वाहा पूर्णकम्बुधराय स्वाहा दीदाराय स्वाहा अबीरवे स्वाहा भैरवे स्वाहा भीमाय स्वाहा भीराय स्वाहा त्रिपुर भैरवे स्वाहा मारूढ़ाय स्वाहा रुद्राय स्वाहा महाभैरव पूजिताय स्वाहा निर्मणाय स्वाहा हस्ने स्वाहा चंडाय स्वाहा करालक दर्शनाय स्वाहा करालाय स्वाहा विकरालाय स्वाहा कुरधरनाजिने स्वाहा रक्तदंताय स्वाहा उर्वकेशे स्वाहा बुधु कुसुमा सुरारूपणाय स्वाहा कादंबरे स्वाहा पटासाय स्वाहा काश्मीरे स्वाहा कुम कुकम प्रियाय स्वाहा ख्यातिये स्वाहा पोसुनाय स्वाहा ऋत्ये स्वाहा बोसुन्वदाय स्वाहा मातंगे स्वाहा वराय स्वाहा मत मात गामन्ये स्वाहा हंसाय स्वाहा हंसगत्ये स्वाहा हंस स्वाहा हंस जुलाश्वरो सहाय स्वाहा पूर्णचंद्रमुख्य स्वाहा श्यामाय स्वाहा समस्ताय स्वाहा श्यामकुटलाय स्वाहा महेशे स्वाहा लेखन्य स्वाहा लेखाय स्वाहा सुलेखाय स्वाहा लेखप्रियाय स्वाहा शंकय स्वाहा शंकस्थाय स्वाहा जलस्थाय स्वाहा जलदेवताय स्वाहा कुरुक्षेत्रवन्ये स्वाहा काश्ये स्वाहा मुद्राय स्वाहा काच्य स्वाहा अविंतकाय स्वाहा अयोध्याय स्वाहा द्वारिकाय स्वाहा मायाय स्वाहा तीर्थाय स्वाहा तीर्थकर प्रियाय स्वाहा प्रकृष्टाय स्वाहा अप्रिमामेयाय स्वाहा ओम काशी कोशस्थाय स्वाहा। तिसुसे शुक्लमसे रुद्रमसे दामासे प्रिय देवतानाम देवता योग्नामी देवता योग्नामी ओष कोशवासिनी है स्वाहा। प्रातः काले कुमारी कुमुद कलिकया जपमाला जपन्ते मध्याह्ने प्रौढरूपा विकसत बदना चारुनेत्रा विशाला संध्यायां वृद्धिरूपा गलत कुछ युगे मुंड माला वहन्ते सा देवी देवदेहा हरिर्निमितां पातु नुहा मुद्रा। ओम कोशके स्वाहा कुशवर्ताय स्वाहा कुशमाय स्वाहा कोशवर्धने स्वाहा कोशदाय स्वाहा पद्मकोशखाय स्वाहा कुसुमाय स्वाहा कुसुमप्रियाय स्वाहा तोतलाय स्वाहा तुलोकोटवे स्वाहा कोटोस्ताय स्वाहा कोटरश्याय स्वाहा भुवे स्वाहा स्वरूपाय स्वाहा स्वरूपाय स्वाहा रूपवन्ये स्वाहा तेजस्विने स्वाहा सुमुख्याय स्वाहा बलदाय स्वाहा बलदान्ये स्वाहा मा कोशे स्वाहा महावार्ताय स्वाहा बुद्ध सम सदा सिंहकाय स्वाहा महागृहराय स्वाहा सोमाय स्वाहा विशोकाय स्वाहा शोकनाशिने स्वाहा साक्षिणे स्वाहा सत्समस्ताय स्वाहा राजस्य स्वाहा रजोवर्ताय स्वाहा तामस्य स्वाहा तमोयुक्ताय स्वाहा गुणत्रि विभावन्ये स्वाहा अव्यक्ताय स्वाहा व्यक्तरूपाय स्वाहा वेद विद्याय स्वाहा शाम्भणे स्वाहा शंकरा कल्पने कल्पाय स्वाहा मनो संकल्प संतन्ये स्वाहा सर्वलोकमयी शक्तिये स्वाहा सर्वस्नानुगोचराय स्वाहा सर्वज्ञानवते वाछाय स्वाहा सर्वहतबोधन्ये स्वाहा जागृत्रे स्वाहा सुमृष्टे स्वाहा सुमस्ताय स्वाहा त्वरकाय स्वाहा त्वराय स्वाहा मंदगत्य स्वाहा मंदहाय स्वाहा मंदमूर्धान्ये स्वाहा पानभूमे स्वाहा पानपाते स्वाहा पानधान करो हताय स्वाहा माधुर्ना रन नेत्राय स्वाहा किचन कन वक्त भाषणाय स्वाहा आशापुराय स्वाहा। देखा ऐसा दख्या ऐसा दख पूजता ऐसा नागवल्यसा नागकन्या ऐसा भोगिनेसा भोगवल्लभा ऐसा सर्वशास्त्रवली विद्या ऐसा सुमस्त्रियेसा धर्मविवादिनेसा श्रुतियेसा शुद्धारायेसा ज्येष्ठायेसा श्रेष्ठायेसा पातालवासिन्येसा मीनाकसायेसा तर्क विद्यायेसा सुभक्त्येसा भक्तिवत्सलायेसा सुनाभव्येसा यातनायेसा जातीयेसा गंभीरायेसा बाहुवर्षतायेसा नागपाशधारा मूर्तियेसा आगाधायेसा नागकुंडलायेसा शुचक्रियायेसा चक्रमध्यस्थायेसा चक्रकोण निवासिनेसा सर्वमंत्रमयी विद्यायेसा संत्रमंत्र ख्रावल्येसा मधोश्रुवाचेसा सुरविस्पन्येसा बामार्येसा ब्रह्मालकायेसा मातृमंडलक्षितायेसा मातृमंडवासिनेसा कुरा कुमार जनिनेसा कुर्यायेसा ओम सुमुखै स्वाहा। तिजुसे शुक्लमसे सूत्रमसे दामासे प्रयो देवतानं देवता यज्ञो गृहणामि देवस्ता यज्ञो गृहणामि ओम ज्वरनाशिन्यै स्वाहा मयि ज्वरनाशिन्यै स्वाहा। शुभस्तं शक्तस्तं तमस्य समयात्वं समयने तमात्माधि ख्यात्वं मन मा दुर्ग घन घना अवेद्यात्वं वेद्यात्वमसि निखिलं त्वं किमपरम् प्रतक् त्वं त्वत्तो भगवती विख्या मही इमे। बोल जगत जननी महामाया राज्ञा भगवत की जय, शारिका भक्ति जय, स्वाला भक्ति जय। अतीताये स्वा विद्यमानाये सा भावने सा पितृमंजने सा सर्वशोक वा युक्त्य सा आहार परिणामने सा पंचभूता निदानाये सा भवसागर तारणे सा कुराये सा गृहवर्ते सा विग्रहाये सा गृहवर्ताये सा रोहिणे सा भूमगर्भाये सा कालाभवे सा कालावर्तने सा कलराहितानाये सा चतुष्टायां भाववत्ये सा जीर्णाये सा जीर्णवक्त्राये सा नूतनाये सा नववल्लभाये सा अजराये सा ऋत्ये सा प्रीतिये सा रतरागवर्धन्ये सा पंचभाषमा बनाये सा पंचषोलशमा धराये सा पंच पतिवर्त शक्ति सा पंच स्थान विबोधनीय सा उदकाये सा वशुस्त्ये सा त्रह वर प्रस्तवन्ये सा रजा शुक्र धरा शक्ति सा झर्राये सा गर्भ धारिणे सा त्रिलिंगाये सा त्रिलिंगाये सा त्रिमूर्ते सा त्रिपराकाशने सा आराघाये सा शिवत्वाये सा कामत्वा नाग ग्रण्ये सा प्राच्ये सा अविचाये सा प्रीतिये सा उदीचे सा दिववर्ष दशाये सा अहम कृत्ये सा अहंकाराये सा बल मायाये सा बल प्रियाये सा शुचिये सा सुवस्तुवाये सा सामदेवे सा सुषाधाये सा श्राद्देवताये सा मात्रे सा मातामये सा तृप्ते सा पितृमात्रे सा पितामहाये सा सुनाशाये सा दायित्र्ये सा पौत्रे सा नेत्रे सा शिशुप्रियाये सा सुनंदाये सा ओम सुमंधाराये सा ओम विषायोन्ये सा सतनंदन्ये सा शशु सुमुख सुधाराये सा बोलाये सा दोला क्रीड बेभर्जन्ये सा उर्विश्ये सा कदले सा केकाये सा विष्काये सा श्रुवर्तने सा खड़वांगदारने सा खड़वांगे सा वामा पजुवर्तने सा लखिप्रियाये सा कालये सा अखिलाये सा लख्याये सा शुभु लक्षणाये सा वर्तने सा सुपथाचाराये सा परिखाये सा खनिये सा वर्तिये सा प्रकारवलयाये सा वेलाये सा मोधोमुदराये सा पोषणी शक्तिये सा शोषणी शक्तिये सा ओम धीरकेश्यै स्वाहा। तिनुषे शुक्लमसे सूत्रमसे नामासे प्रयो देवतानं देवता यो गृह्णामि देवस्ता यो गृह्णामि ओम सलोमशायै स्वाहा। बोल जगजनी महामाया भवनी श्री माता की जय। ओम यह छु दोयम हथ सपदि वन भवनी सहस्रनामुन। नामावली पूर्ण। तो पढ़ियो। ईशा प्रभावम अतुल भगवान अनंतो ब्रह्मा हरेश नैव वक्तुमलं बलं च सचण्डिका किल जगत परिपालना ये नाशा इचा शुभ मितं करो ते त्रय पोषण तुलिव आहुती। ललितायै स्वाहा मसलायै स्वाहा तन्वै स्वाहा वेदावधारण्यै स्वाहा नरसुकृपानमुक्तायै स्वाहा नर्मुडासुभूषणायै स्वाहा अक्रीडारत्यै स्वाहा ॐ शार्यै स्वाहा शारिका काशभाष्यै स्वाहा शाम्भुर्यै स्वाहा गरुडाविद्यायै स्वाहा वर्णायै स्वाहा वर्णाच्युतायै स्वाहा वरायै स्वाहा मंडस्थायै स्वाहा दंडो ध्रूम्रवस्धरायै स्वाहा मीनमूर्तधरायै स्वाहा मूर्तायै स्वाहा वन्दायै स्वाहा प्रतिमाश्यायै स्वाहा अमूर्तायै स्वाहा निजरूपायै स्वाहा शालिग्राम मछला शुच्यै स्वाहा सुनृत्यै स्वाहा संस्कार रूपायै स्वाहा संस्कारायै स्वाहा संस्कृत्यै स्वाहा प्रकाशदायै स्वाहा देशभाषायै स्वाहा गातायै स्वाहा गीत्यै स्वाहा प्रेलिकायै स्वाहा इडायै स्वाहा पिङ्गलायै स्वाहा पिङ्गायै स्वाहा शुनायै स्वाहा सर्वाहिन्यै स्वाहा सर्वशेष स्वाहाय स्वाहा त्वालसुतायै स्वाहा काकिन्यै स्वाहा अमृजीवन्यै स्वाहा अनुरूपायै स्वाहा भद्रूपायै स्वाहा लद्रूपायै स्वाहा गुरुसुतायै स्वाहा सुविस्ताक्वारायै स्वाहा जगमायै स्वाहा देव्यै स्वाहा कृतिकल्पप्रदाय प्रवायै स्वाहा विश्वक्रान्तिहायै स्वाहा विश्वनिरीशाय स्वाहा जितेन्द्रायै स्वाहा विश्वरूपायै स्वाहा चिदानन्दायै स्वाहा परम ब्रह्म प्रबोधान्यै स्वाहा निराकारायै स्वाहा निर्वरायै स्वाहा मित्र्यै स्वाहा सचवर्धन्यै स्वाहा पुरुषाज्ञान्यै स्वाहा विनायै स्वाहा ख्यात्यै स्वाहा कपिलादिन्यै स्वाहा विभक्तसेवनायै स्वाहा प्रज्ञाजनकृत्यै स्वाहा बोश्रुत्यै स्वाहा नरिहायै स्वाहा स्मृतिकायै स्वाहा सर्वलोकसेवतायै स्वाहा सेवायै स्वाहा सेवाप्रियायै स्वाहा सेवायै स्वाहा सेवाफलवर्धन्यै स्वाहा लोको कल्कप्रियाय कलायै स्वाहा दुष्टमिलविनाशिन्यै स्वाहा प्रेक्षायै स्वाहा दृष्टियै स्वाहा खड्वाधारायै स्वाहा दुरानित्यै स्वाहा अविष्णुलुप्त्यै स्वाहा वलगायै स्वाहा सुजिन्यै स्वाहा समस्तवारणायै स्वाहा ॐ वीरभूयै स्वाहा वीरमात्रै स्वाहा ॐ वीरसूयै स्वाहा ॐ वीरनद्यै स्वाहा ॐ जय श्रियै स्वाहा जय दिशायै स्वाहा जय दयायै स्वाहा जय वर्धिन्यै स्वाहा सुभाग सुभाकारायै स्वाहा सर्वसौभाग्यवर्धिन्यै स्वाहा क्षेमकर्यै स्वाहा सिद्धरूपायै स्वाहा सत्यकीर्त्यै स्वाहा पंचदेवतायै स्वाहा सर्वतीर्थमयी मूर्त्यै स्वाहा सर्वदेवमयी प्रभायै स्वाहा सर्वदेवमयी शक्त्यै स्वाहा। प्रयो देवतानां देवता जातु बेसे सुनावासे सोमरात यतो निदाहते देवासना। परिष्ट विश्वासे नावेते सिंधु दार्थ यत्ने स ओम सर्वमंगल मंगलाय स्वाहा। पुन्हा तिजू करी मराबे। ओम सर्वमंगल मंगलाय स्वाहा। त्रय रनिंग आहुती। पटम सहस्रनामे अंबाया रुद्रामाजितं चतुर्वर्ग प्रथम सत्यम नंदकेन प्रकाशतम। नाथ परतरो मंत्रो नाथ परतरो तेव्हा नाथ परतर विद्यातीर्थ नाथ परम परम। ते धन्या कृते पाहिस्ते ते भावे पूजताम एक भावा मुद्रा नित्यम येई ते महीश्वरम। देवतानां देवता ब्रह्मा ते पूजता भूयानो वरदा लोके साधून विश्वमंगला। इतमेव प्राण विधात्र पूर्व त्रैलोक्यमुनिं रूपम आक्षम हरे मीन मारा पाहन माया माया कुंडली क्रियामत काली कला मालिनी मातंगी विजाजे अभोगती दिवेश्वा शंभु शक्ते शंकर बलपात्र वाक वाक धनी भैरवी हेम करी त्रिपुरा परापरमी माता कुमार। अनेक मंत्र पाठुने आत्मे पार निवारनाथम इष्टदेव प्रणनाथम भगवते आमा कामा टंकटाने तारे पार्व जगनी शारिका भक्ति शारदा भक्ति महाराज्ञा भक्ति ज्वाला भक्ति मृडा भक्ति वैकुर भक्ति वत्सा भक्ति गंगा भक्ति यमुना भक्ति कालिका भक्ति सद लक्ष्मी महालक्ष्मी मातृभूषण संजीवनी देव भवानी सहस्रनामे समा स्वाधा स्वाधा प्रीता प्रीता स्तो। तत्प्रमाणे तालमासे अनेन महीने का, पक्ष का, तिथि का, वार का, पूर देवा, इसका ध्यान रखना है। एते रुद्र रुद्रदुंताल तंत्र नदीश्वर संवादे बावली सहस्रामे सहस्र संपूर्ण। अच्युत महाराजात इंद्रा खेन ते करें वेनु करण। ओम असे श्री इंद्रागी स्तोत्र मंत्र से सुचे पुरांद्रशे अनुष्ठा छंदा श्री इंद्रागी देव भगवती देवता लक्ष्मी बीजम भुवनेश्वरी शक्तिम माहेश्वरी कीलकम गायत्री सावित्री सरस्वती कौचाय आत्म पार निवारणार्थम श्री इंद्रागी भगवती प्रसन्नार्थम संतुष्टम महामंत्र पाठे होमे जपे विनियोग करो मारा करन्यासन। ओम महालक्ष्मी अंकुशभ्याम नमः। ओम भुवनेश्वरी तर्भ्याम नमः। ओम महेश्वरी मध्भ्याम नमः। ओम वर्षिताय अनुकाम नमः। ओम सहस्रामे कनिष्काम नमः। ओम द्राकी करतल पुष्भ्याम नमः। कर मारा आग्न्यासन। ओम महालक्ष्मी हृदयाय नमः। ओम भुवनेश्वरी शिरसे स्वाहा। ओम महेश्वरी शुकाय शिरवाय वशिष्ठ। ओम वर्षिताय कवचाय हुम। ओम सहस्रामे नेत्राय वष्ट। ओम इंद्राकी अस्त्राय पट। करो मारा मुग्ध्यानन इंद्रा क्यों इंद्राकी दिवसाम देवे पीतवस्त्रां शोभामयास्त्रां नैके दक्षिणे कचमाल नेत्रा सहस्रनाम सूर्याभां नरलङ्कार भूषेता प्रसन्न वदनं नित्यम् अप्सरोगण सेवे सुदुर्गासो वन्दिना पाजाकुदनं पर त्रैलोक्यमोहिन्यं देवीं भवानीं ब्रह्म दी मारा आहुति। सत्पदे वेदमय पापशाब्दिमय तनेन्द्र प्रचोदयात् स्वाहा। सत्पदे वेदमय पापशाब्दिमय तनेन्द्र प्रचोदयात् स्वाहा। सत्पदे वेदमय पापशाब्दिमय तनेन्द्र प्रचोदयात्। त्रय मारा अमुक अमुक इंद्रा की। ओम ह्रीं श्रीं इंद्राकी श्रीं पैं स्वाहा। ओम ह्रीं श्रीं इंद्राकी श्रीं पैं स्वाहा। ओम ह्रीं श्रीं इंद्राकी श्रीं पैं स्वाहा। त्रय मारा रनिंग इंद्राकी नमसा देवी देवता संधारता कुंश देवी दुर्गा नटवर्षता काजानी मा देवी रणघंट मात गायत्री दसगायत्रे ब्रह्मणी ब्रह्मादेनी नारायणी भद्रकाली रुद्राणी कृष्णमंगल अग्नालार्द्र मोक्षे कौनरात्र बसेन निक्षमा सहस्राक्षे विस्मय सुलतरे मुद्र मुक्त केशे गुर पम बला अंधा नंदा मृगत्रिष्वा प्रेया शुद्धि कराली च प्रजा परमेश्वरी इंद्राणी चंद्रपाच शक्ती परायण मशा सरजा महारत्रे चामडा गर्भजीवता वरण समी च भीम भैरवनाथेन सत्य सुमरटे मी दावदालक्ष्मी सरस्वती अंधा विजापुरे नामास्तु जाबराजेता भवानी पार्वती कायम वदम का शेवा शिवा भवानी रुद्राणी शंकरार्जुनी सुदासो मोहिनी देवी सुंदरी भुवनेश्वरी। ओम करे मारा तर्पण। अनेक मंत्र पाठिने आत्मी पार निवार्थम श्री इंद्राकी देवी प्रियनाथम भगवती आमा कामा टंगडी टंगडानी तारा पार्वती यज्ञ श्री शारिका भगवती श्री शारदा भगवती श्री महाराज्ञा भगवती श्री ज्वाला भगवती श्री रोडा भक्ति वैकुर भक्ति वत्सा भक्ति गंगा भक्ति यमुना भक्ति कालिका भक्ति सदलक्ष्मी महालक्ष्मी मातृभूर संजीव सहस्रनामे देवी इंद्रा की भगवती। सुप्रवरा स्वांगा स्वांगा प्रीतात प्रीता स्तो पनाशन देवी मे मना पांत्रे मरा बेवा पनाशन देवी शवंता पनाशन देवी शवना पनाशन देवी शवंता देव मारा सा निलावेना देव मारा करी आनंद मारा तुले आनंद तुले मारा वो करी मारा लीला लीला है ना आ करी अर्चन सटी माझ्या भोवती करी सार पार मशरिक ये बजे आशाए दामन चोनी रटने आय। दामन है चोनी त आसर है चोनी दामन चोन माता रटने आय। वुनकन कि समयान अस पतर पैमत त्रमती असी हेरी पेठ बोन यह विनती करनी आय my रग्न्याय यह विनती करनी आय my शारिकाय यह विनती करनी आय मज्वालाय दामन चोन माता रटने आय। अस दखो सज मय तंग छी आमत द्रामती वनने चे पनुन हाल हाल बोल मजी कर सोन वपाए दामन चोन माता रटने आय। कसवनो चे निशमय कुसी बोझ म्योनी बड़ी खोत बड़े आश दुख में चोनी चेरोस कुस बोझम कश म्यान माए दामन चोन माता रटने आय। कांता मजब सान सान नादन पादन चानन अस पुशी रो पान हृदयस म्यानिस मांस करत जाए दामन चोन माता रटने आय। वहरित मूर्छ साई मंगाचे बेख्या पन्ने अत दितम स्वखत संपदा प्राणान अस्तेशी चान बर गाए दामन चोन माता रटने आय। बोल भवानी श्री माता की जय। आज के आनंद की जय। हमारे संतनों की जय। हमारे भक्तों की जय। अपने अपने माता पिता की जय। अपने अपने गुरु महाराज की जय। सनातन धर्म की जय। सब संतन की जय।